श्रीमच्छंकर भगवत्पाद विरचितम् श्रीमद्भगवद्गीता भाष्यम् तृतीयोऽध्यायः। शास्त्रस्य प्रवृत्तिनिवृत्तिविषयभूते द्वे बुद्धि भगवता निर्दिष्टे सांख्ये बुद्धिः योगे बुद्धिः इति च। तत्र प्रजहाति यदा कामान् इति आरभ्य अध्यायपरिसमाप्तेः सांख्यबुद्ध्याश्रितानां सन्न्यासं कर्तव्यम् उक्त्वा तेषां तन्निष्ठतया एव च कृतार्थता उक्ता। एषा ब्राह्मी स्थितिः इति। अर्जुनाय च कर्मण्येवाधिकारस्ते मा ते संगोऽस्त्वकर्मणि इति कर्म एव कर्तव्यम् उक्तवान्। योगबुद्धिम् आश्रित्य न तत एव श्रेयः प्राप्तिम् उक्तवान्। तदेतद् आलक्ष्य पर्याकुलीकृतबुद्धिः अर्जुनः उवाच, कथं भक्ताय श्रेयोऽर्थिने यत् साक्षात् श्रेयः प्राप्तिसाधनं सांख्यबुद्धिनिष्ठां श्रावयित्वा मां कर्मणि दृष्टान् एकान् अर्थयुक्ते पारम्पर्येण अपि अनैकान्तिकश्रेयप्राप्तिफले नियुञ्जात् इति युक्तः पर्याकुलीभावः अर्जुनस्य तत् अनुरूपश्च प्रश्नः जायसि चेत् इत्यादिः प्रश्नापाकरणवाक्यं च भगवतः युक्तं यथोक्तविभागविषये शास्त्रे। केचित्तु अर्जुनस्य प्रश्नार्थम् अन्यथा कल्पयित्वा तत्प्रतिकूलं भगवतः प्रतिवचनं वर्णयन्ति। यथा च आत्मना सम्बन्धग्रन्थे गीतार्थो निरूपितः तत्प्रतिकूलं च इह पुनः प्रश्नप्रतिवचनयोः अर्थं निरूपयन्ति। कथं? तत्र सम्बन्धग्रन्थे तावत् सर्वेषाम् आश्रमिणां ज्ञानकर्मणोः समुच्चयः गीताशास्त्रे निरूपितः अर्थः इति उक्तम्। पुनः विशेषितं च यावज्जीवश्रुतिचोदितानि कर्माणि परित्यज्य केवलाद् एव ज्ञानात् मोक्षः प्राप्यते इति एतत् एकान्तेन एव प्रतिषिद्धम् इति। इह तु आश्रमविकल्पं दर्शयता यावज्जीवश्रुतिचोदितानाम् एव कर्मणां परित्याग उक्तः। तत् कथम् ईदृशं विरुद्धम् अर्थम् अर्जुनाय ब्रूयात् भगवान्? श्रोता वा कथं विरुद्धम् अर्थम् अवधारयेत्? तत्र एतत् स्यात्, गृहस्थानाम् एव श्रौतकर्मपरित्यागेन केवलाद् एव ज्ञानात् मोक्षः प्रतिषिध्यते, न तु आश्रमान्तराणाम् इति। एतद् अपि पूर्वोत्तरविरुद्धम् एव। कथं? सर्व आश्रमिणां ज्ञानकर्मणोः समुच्चयो गीताशास्त्रे निश्चितः अर्थः इति प्रतिज्ञाय इह कथं तद्विरुद्धं केवलाद् एव ज्ञानात् मोक्षं ब्रूयात् आश्रमान्तराणाम्? अथ मतं श्रौतकर्मापेक्षया एतद्वचनं केवलादेव ज्ञानात् श्रौतकर्मरहितात् गृहस्थानां मोक्षः प्रतिषिध्यते इति। तत्र गृहस्थानां विद्यमानम् अपि स्मार्तं कर्म अविद्यमानवत् उपेक्ष्य ज्ञानात् एव केवलात् इत्युच्यते इति। एतद् अपि विरुद्धम्। कथं? गृहस्थस्यैव स्मार्तकर्मणा समुच्यतात् ज्ञानात् मोक्षः प्रतिषिध्यते, न तु आश्रमान्तराणाम् इति कथं विवेकिभिः शक्यम् अवधारयितुम्? किञ्च
यदि मोक्षसाधनत्वेन स्मार्तानि कर्माणि ऊर्ध्वरेतसां समुच्चीयन्ते तथा गृहस्थस्यापि इष्यतां स्मार्तैरेव समुच्चयो न श्रौतैः। अथ श्रौतैः स्मार्तैश्च गृहस्थस्यैव समुच्चयः मोक्षाय ऊर्ध्वरेतसां तु स्मार्तकर्ममात्रसमुच्चितात् ज्ञानात् मोक्ष इति। तत्र एवं सति गृहस्थस्य आयासबाहुल्यात् श्रौतं स्मार्तं च बहुदुःखरूपं कर्म शिरसि आरोपितं स्यात्। अथ गृहस्थस्यैव आयासबाहुल्यकारणात् मोक्षः स्यात्, न आश्रमान्तराणां श्रौतनित्यकर्मरहितत्वात् इति। तदपि असत्। सर्वोपनिषत्सु इतिहासपुराणयोगशास्त्रेषु च ज्ञानाङ्गत्वेन मुमुक्षोः सर्वकर्मसन्न्यासविधानात् आश्रमविकल्पसमुच्चयविधानाच्च श्रुतिस्मृत्योः। सिद्धस्तरी सर्व आश्रमिणां ज्ञानकर्मणोः समुच्चयः न मुमुक्षोः सर्वकर्मसन्न्यासविधानात्। पुत्रैषणाया वित्तैषणायाश्च लोकैषणायाश्च व्युत्थायाथ भिक्षाचर्यं चरन्ति। तस्मात् न्यासम् एषां तपसाम् अतिरिक्तम् आहुः। न्यास एव अत्यरेचयत् इति। न कर्मणा न प्रजया धनेन त्यागेन एके अमृतत्वम् आनशुः इति च। ब्रह्मचर्याद् एव प्रव्रजेत् इत्याद्याः श्रुतयः। त्यज धर्मम् अधर्मम् च उभे सत्यानृते त्यज। उभे सत्यानृते त्यक्त्वा येन त्यजसि तत् त्यज। संसारम् एव निस्सारम् दृष्ट्वा सारसिदृक्षया प्रव्रजन्ति अकृतोद्वाहाः परं वैराग्यम् आश्रिताः इति बृहस्पतिः। कर्मणा बध्यते जन्तुर्विद्यया च विमुच्यते। तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः इति शुकानुशासनम्। इह अपि च सर्वकर्माणि मनसा सन्न्यस्य इत्यादि। मोक्षस्य च अकार्यत्वात् मुमुक्षोः कर्मानर्थक्यम्। नित्यानि प्रत्यवायपरिहारार्थम् अनुष्ठेयानि इति चेत् न असन्न्यासिविषयत्वात् प्रत्यवायप्राप्तेः न हि अग्निकार्यादि अकरणात् सन्न्यासिनः प्रत्यवायः कल्पयितुं शक्यो यथा ब्रह्मचारिणाम् असन्न्यासिनाम् अपि कर्मिणां न तावत् नित्यानां कर्मणाम् अभावात् एव भावरूपस्य प्रत्यवायस्य उत्पत्तिः कल्पयितुं शक्या कथमसतः सज्जायेत इति। असतः सज्जन्मासम्भवश्रुतेः यदि विहिताकरणात् असम्भाव्यम् अपि प्रत्यवायं ब्रूयात् वेदः तदा अनर्थकरो वेदः अप्रमाणम् इति उक्तं स्यात्। विहितस्य करणाकरणयोः दुःखमात्रफलत्वात् तथा च कारकं शास्त्रं न ज्ञापकम् इति अनुपपन्नार्थं कल्पितं स्यात्। न च एतत् इष्टम्। तस्मात् न सन्न्यासिनां कर्माणि अतो ज्ञानकर्मणोः समुच्चयानुपपत्तिः। ज्ञायसी चेत् कर्मणस्ते मता बुद्धिः इति। अर्जुनस्य प्रश्नानुपपत्तेश्च। यदि हि भगवता द्वितीयेऽध्याये ज्ञानं कर्म च समुच्चित्य त्वया अनुष्ठेयम् इत्युक्तं स्यात् ततः अर्जुनस्य प्रश्नः अनुपपन्नः जायसी चेत् कर्मणस्ते मता बुद्धिः इति।
अर्जुनाय चेत् बुद्धिकर्मणि त्वया अनुष्ठेये इत्युक्ते या कर्मणो जायसी बुद्धिः सापि उक्तैव इति तत्किं कर्मणि घोरे मां नियोजयसि केशव इति उपालम्बः प्रश्नो वा न कथञ्चन उपपद्यते। न च अर्जुनस्यैव जायसी बुद्धिः न अनुष्ठेया इति भगवता उक्तं पूर्वम् इति कल्पयितुं युक्तं येन जायसी चेत् इति विवेकतः प्रश्नः स्यात्। यदि पुनः एकस्य पुरुषस्य ज्ञानकर्मणोर्विरोधात् युगपदनुष्ठानं न सम्भवति इति भिन्नपुरुषान् अनुष्ठेयत्वं भगवता पूर्वमुक्तं स्यात् ततोऽयं प्रश्न उपपन्नः जायसी चेत् इत्यादिः। अविवेकतः प्रश्नकल्पनायामपि भिन्नपुरुषानुष्ठेयत्वेन ज्ञानकर्मनिष्ठयोः भगवतः प्रतिवचनं न उपपद्यते। न च अज्ञाननिमित्तं भगवत्प्रतिवचनं कल्पनीयम्। अस्माच्च भिन्नपुरुषानुष्ठेयत्वेन ज्ञानकर्मनिष्ठयोः भगवतः प्रतिवचनदर्शनात् ज्ञानकर्मणोः समुच्चय अनुपपत्तिः। तस्मात् केवलाद् एव ज्ञानात् मोक्ष इति एषः अर्थः निश्चितो गीतासु सर्वोपनिषत्सु च। ज्ञानकर्मणोः एकं वद निश्चित्य इति च एकविषयैव प्रार्थना अनुपपन्ना उभयोः समुच्चयसम्भवे। कुरु कर्मैव तस्मात् त्वम् इति च ज्ञाननिष्ठासम्भवम् अर्जुनस्य अवधारणेन दर्शयिष्यति। प्रथमः श्लोकः। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। अन्वयः। हे जनार्दन, कर्मणः बुद्धिः जायसी ते मता चेत् तत् हे केशव मां घोरे कर्मणि किं नियोजयसि। भाष्यम्। जायसी श्रेयसी चेत् यदि कर्मणः सकाशात् ते तव मता अभिप्रेता बुद्धिः ज्ञानं हे जनार्दन। यदि बुद्धिकर्मणि समुचिते इष्टे तदा एकं श्रेयस्साधनम् इति कर्मणो जायसी बुद्धिः इति कर्मणः अतिरिक्तकरणं बुद्धेः अनुपपन्नम् अर्जुनेन कृतं स्यात्। न हि तदेव तस्मात् फलतः अतिरिक्तं स्यात्। तथा च कर्मणः श्रेयस्करी भगवतोक्ता बुद्धिः अश्रेयस्करं च कर्म कुर्विति मां प्रतिपादयति। तत् किं नु कारणम् इति भगवत उपालम्बम् इव कुर्वन् तत्किं कस्मात् कर्मणि घोरे क्रूरे हिंसालक्षणे मां नियोजयसि केशव इति च यदाह तच्च न उपपद्यते। अथ स्मार्तेनैव कर्मणा समुच्चयः सर्वेषां भगवता उक्तः अर्जुनेन च अवधारितश्चेत् तत्किं कर्मणि घोरे मां नियोजयसि इत्यादि कथं युक्तं वचनम्। द्वितीयः श्लोकः। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। अन्वयः। व्यामिश्रेण इव वाक्येन मे बुद्धिं मोहयसि इव तत् निश्चित्य एकं वद येन अहं श्रेयः आप्नुयाम्। भाष्यम्। किञ्च व्यामिश्रेणेव यद्यपि विविक्ताभिधायी भगवान् तथापि मम मन्दबुद्धेः व्यामिश्रम् इव भगवद्वाक्यं प्रतिभाति। तेन मम बुद्धिं मोहयसि इव मम बुद्धिव्यामोहापनायाय
हि प्रवृत्तः त्वं तु कथं मोहयसि? अतः ब्रवीमि बुद्धिं मोहयसि इव मे मम इति। त्वं तु भिन्नकर्तृकयोः ज्ञानकर्मणोः एकपुरुष अनुष्ठानसम्भवं यदि मन्यसे तत्रैवं सति तत् यतयोः एकं बुद्धिं कर्म वा इदमेव अर्जुनस्य योग्यं बुद्धिशक्त्यवस्थानुरूपम् इति निश्चित्य वद ब्रूहि। येन ज्ञानेन कर्मणा वा अन्यन्तरेण श्रेयः अहम् आप्नुयाम् प्राप्नुयाम् इति यदुक्तं तत् अपि न उपपद्यते। यदि हि कर्मनिष्ठायां गुणभूतम् अपि ज्ञानं भगवता उक्तं स्यात् तत् कथं तयोः एकं वद इति एकविषयैव अर्जुनस्य शुश्रूषा स्यात्। न हि भगवता पूर्वम् उक्तम् अन्यतरद् एव ज्ञानकर्मणोः वक्ष्यामि नैव द्वयम् इति येन उभयप्राप्त्यसम्भवम् आत्मनो मन्यमानः एकमेव प्रार्थयेत्। प्रश्नानुरूपम् एव प्रतिवचनं श्रीभगवान् उवाच। तृतीयः श्लोकः। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। अन्वयः। हे अनघ, अस्मिन् लोके साङ्ख्यानां ज्ञानयोगेन योगिनां कर्मयोगेन द्विविधा निष्ठा पुरा मया प्रोक्ता। भाष्यम्। लोके अस्मिन् शास्त्रार्थ अनुष्ठान अधिकृतानां त्रैवर्णिकानां द्विविधा द्विप्रकारा निष्ठा स्थितिः अनुष्ठेयतात्पर्यं पुरा पूर्वं सर्गादौ प्रजाः सृष्ट्वा तासाम् अभ्युदय निःश्रेयस प्राप्तिसाधनं वेदार्थसम्प्रदायम् आविष्कुर्वता प्रोक्ता मया सर्वज्ञेन ईश्वरेण हे अनघ अपाप। तत्र का सा द्विविधा निष्ठा इत्याह। तत्र ज्ञानयोगेन ज्ञानम् एव योगः तेन साङ्ख्यानाम् आत्मा अनात्म विषय विवेक विज्ञानवतां ब्रह्मचर्याश्रमाद् एव कृतसन्न्यासानां वेदांत विज्ञान सुनिश्चितार्थानां परमहंस परिव्राजकानां ब्रह्मणि एव अवस्थितानां निष्ठा प्रोक्ता। कर्मयोगेन कर्म एव योगः कर्मयोगः तेन कर्मयोगेन योगिनां कर्मिणां निष्ठा प्रोक्ता इति अर्थः। यदि च एकेन पुरुषेण एकस्मै पुरुषार्थाय ज्ञानं कर्म च समुच्चित्य अनुष्ठेयं भगवता इष्टम् उक्तं वक्ष्यमाणं वा गीतासु वेदेषु च उक्तं कथम् इह अर्जुनाय उपसन्नाय प्रियाय विशिष्ट भिन्न पुरुषकर्तृके एव ज्ञानकर्मनिष्ठे ब्रूयात्। यदि पुनः अर्जुनः ज्ञानं कर्म च द्वयं श्रुत्वा स्वयम् एव अनुष्ठास्याति अन्येषां तु भिन्नपुरुष अनुष्ठेयतां वक्ष्यामि इति मतं भगवतः कल्प्येत। तदा रागद्वेषवान् अप्रमाणभूतो भगवान् कल्पितः स्यात्। तच्च अयुक्तम्। तस्मात् कयापि युक्त्या न समुच्चयो ज्ञानकर्मणोः। यत् अर्जुनेन उक्तं कर्मणो जायस्त्वं बुद्धेः तच्च स्थितम् अनिराकरणात्। तस्याश्च ज्ञाननिष्ठायाः सन्न्यासिनाम् एव अनुष्ठेयत्वं भिन्नपुरुष अनुष्ठेयत्ववचनात् भगवतः एवमेव अनुमतम् इति गम्यते। मां च बन्धकारणे कर्मणि एव नियोजयसि इति विषण्णमनसम् अर्जुनं कर्म नारभे इत्येवं मन्वानम् आलक्ष्य आह भगवान् न कर्मणाम् अनारम्भात् इति। अथवा ज्ञानकर्मनिष्ठयोः परस्परविरोधात्
एकेन पुरुषेण युगपत् अनुष्ठातुम् अशक्यत्वे सति इतरेतर अनपेक्षयोः एव पुरुषार्थहेतुत्वे प्राप्ते कर्मनिष्ठाया ज्ञाननिष्ठाप्राप्तुहेतुत्वेन पुरुषार्थहेतुत्वम् न स्वातन्त्र्येण। ज्ञाननिष्ठा तु कर्मनिष्ठोपायलब्धात्मिका सती स्वातन्त्र्येण पुरुषार्थहेतुः अन्य अनपेक्षा इति एतम् अर्थम् प्रदर्शयन् आह भगवान्। says चतुर्थः श्लोकः न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनाद् एव सिद्धिं समधिगच्छति। अन्वयः कर्मणाम् अनारम्भात् पुरुषः नैष्कर्म्यं न अश्नुते, कर्मणां च सन्न्यसनात् एव सिद्धिं न समधिगच्छति। भाष्यम् न कर्मणां क्रियाणां यज्ञादीनाम् इह जन्मनि जन्मान्तरे वा अनुष्ठितानाम् उपात्तदुरितक्षयहेतुत्वेन सत्त्वशुद्धिकारणानां तत्कारणत्वेन च ज्ञानोत्पत्तिद्वारेण ज्ञाननिष्ठाहेतूनां ज्ञानम् उत्पद्यते पुंसां क्षयात् पापस्य कर्मणः यथा दर्शतलप्रख्ये पश्यति आत्मानमात्मनि इत्यादि स्मरणात् अनारम्भात् अननुष्ठानात् नैष्कर्म्यं निष्कर्मभावं कर्मशून्यतां ज्ञानयोगेन निष्ठां निष्क्रियात्मस्वरूपेणैव अवस्थानम् इति यावत् पुरुषः न अश्नुते न प्राप्नोति इति अर्थः। कर्मणाम् अनारम्भान् नैष्कर्म्यं न अश्नुते इति वचनात् तद्विपर्ययात् तेषाम् आरम्भात् नैष्कर्म्यम् अश्नुते इति गम्यते। कस्मात् पुनः कारणात् कर्मणाम् अनारम्भान् नैष्कर्म्यं न अश्नुते इति उच्यते। कर्मारम्भस्य एव नैष्कर्म्य उपायत्वात्। न हि उपायम् अन्तरेण उपेयप्राप्तिः अस्ति। कर्मयोगोपायत्वं च नैष्कर्म्यलक्षणस्य ज्ञानयोगस्य श्रुतौ इह च प्रतिपादनात्। श्रुतौ तावत् प्रकृतस्य आत्मलोकस्य वेद्यस्य वेदनोपायत्वेन तम् एतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन इत्यादिना कर्मयोगस्य ज्ञानयोगोपायत्वं प्रतिपादितम्। इह अपि च सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः। योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् इत्यादि प्रतिपादयिष्यति। ननु च अभयं सर्वभूतेभ्यो दत्त्वा नैष्कर्म्यम् आचरेत् इत्यादौ कर्तव्यकर्मसन्न्यासादपि नैष्कर्म्यप्राप्तिं दर्शयति। लोके च कर्मणाम् अनारम्भात् नैष्कर्म्यम् इति प्रसिद्धतरम्। अतश्च नैष्कर्म्यार्थिनः किं कर्मारम्भेण इति प्राप्तम्। अत आह न च सन्न्यसनाद् एव इति। नापि सन्न्यसनाद् एव केवलात् कर्मपरित्यागमात्राद् एव ज्ञानरहितात् सिद्धिं नैष्कर्म्यलक्षणां ज्ञानयोगेन निष्ठां समधिगच्छति न प्राप्नोति। कस्मात् पुनः कारणात् कर्मसन्न्यासमात्रादेव केवलात् ज्ञानरहितात् सिद्धिं नैष्कर्म्यलक्षणां पुरुषो न अधिगच्छति इति हेत्वाकाङ्क्षायाम् आह। पंचमः श्लोकः न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। अन्वयः कश्चित् जातु क्षणम् अपि अकर्मकृत् न हि तिष्ठति। प्रकृतिजैः गुणैः सर्वः हि अवशः कर्म कार्यते। भाष्यम् न हि यस्मात् क्षणमपि कालं जातु कदाचित् कश्चित् तिष्ठति अकर्मकृत् सन्।
कस्मात् कार्यते प्रवर्त्यते हि यस्मात् अवश एव अस्वतंत्र एव कर्म सर्वः प्राणी प्रकृतिजैः प्रकृतितो जातैः सत्वरजस्तमोभिः गुणैः अज्ञ इति वाक्यशेषः यतो वक्ष्यति गुणैर्यो न विचाल्यते इति। सांख्यानां पृथक्करणात् अज्ञानाम् एव हि कर्मयोगः न ज्ञानिनाम्। ज्ञानिनां तु गुणैः अचाल्यमानानां स्वतश्चलनाभावात् कर्मयोगो न उपपद्यते। तथा च व्याख्यातं वेदाविनाशिनम् इत्यत्र। यत्त्वज्ञात्मज्ञः चोदितं कर्म नारभते इति तत् असत् एव इत्याह। षष्ठः श्लोकः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। अन्वयः यः कर्म इंद्रियाणि संयम्य मनसा इंद्रियार्थान् स्मरन् आस्ते सः विमूढात्मा मिथ्याचारः उच्यते। काण्डक्ट्। भाष्यम् कर्मेन्द्रियाणि हस्तादीनि संयम्य संहृत्य यः आस्ते तिष्ठति मनसा स्मरन् चिन्तयन् इन्द्रियार्थान् विषयान् विमूढात्मा विमूढ अंतःकरणः मिथ्याचारः मृषाचारः पापाचारः सः उच्यते। सप्तमः श्लोकः यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। अन्वयः हे अर्जुन यः तु मनसा इन्द्रियाणि नियम्य असक्तः कर्म इन्द्रियैः कर्मयोगम् आरभते सः विशिष्यते। भाष्यम् यस्तु पुनः कर्मणि अधिकृतः अज्ञः बुद्धीन्द्रियाणि मनसा नियम्य आरभते अर्जुन कर्मेन्द्रियैः वाक्पाणि आदिभिः किम् आरभते इत्याह कर्मयोगम् असक्तः सन् फल अभिसन्धिवर्जितः सः विशिष्यते इतरस्मात् मिथ्याचारात्। यतः एवम् अष्टमः श्लोकः नियतं कुरु कर्म त्वं कर्मज्जायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। अन्वयः त्वं नियतं कर्म कुरु अकर्मणा हि कर्म जायः ते शरीरयात्रा च अपि अकर्मणः न प्रसिद्ध्येत्। भाष्यम् नियतं नित्यं शास्त्रोपदिष्टम् यो यस्मिन् कर्मणि अधिकृतः फलाय च अश्रुतं तत् नियतं कर्म तत् कुरु त्वं हे अर्जुन यतः कर्म जायः अधिकतरं फलतः हि यस्मात् अकर्मणः अकरणात् अनारम्भात्। कथं शरीरयात्रा शरीरस्थितिः अपि च ते तव न प्रसिद्ध्येत् प्रसिद्धिं न गच्छेत् अकर्मणः अकरणात्। अतः दृष्टः कर्मा कर्मणोर्विशेषो लोके यच्च मन्यसे बन्धार्थत्वात् कर्म न कर्तव्यम् इति तदप्यसत्। कथम्? नवमः श्लोकः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर। अन्वयः यज्ञार्थात् कर्मणः अन्यत्र अयं लोकः कर्मबन्धनः हे कौन्तेय मुक्तसंगः तत् अर्थं कर्म समाचर। भाष्यम् यज्ञो वै विष्णुः इति श्रुतेः यज्ञः ईश्वरः तदर्थं
यत् क्रियते तत् यज्ञार्थं कर्म। तस्मात् कर्मणः अन्यत्र अन्येन कर्मणा लोकः अयम् अधिकृतः कर्मकृत् कर्मबन्धनः कर्मबन्धनं यस्य सोऽयं कर्मबन्धनः लोकः न तु यज्ञार्थात्। अतः तदर्थं यज्ञार्थं कर्म कौन्तेय मुक्तसङ्गः कर्मफलसङ्गवर्जितः सन् समाचर निर्वर्तय। इतश्च अधिकृतेन कर्म कर्तव्यम्। 10. श्लोकः। सह यज्ञाः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोस्त्विष्टकामधुक्। अन्वयः। पुरा प्रजापतिः सह यज्ञाः प्रजाः सृष्ट्वा अनेन यूयं प्रसविष्यध्वम् एषः वः इष्टकामधुक् अस्तु इति उवाच। भाष्यम्। सह यज्ञाः यज्ञसहिताः प्रजाः त्रयो वर्णाः ताः सृष्ट्वा उत्पाद्य पुरा पूर्वं सर्गादौ उवाच उक्तवान् प्रजापतिः प्रजानां स्रष्टा अनेन यज्ञेन प्रसविष्यध्वम् प्रसवः वृद्धिः उत्पत्तिः तं कुरुध्वम्। एष यज्ञः वः युष्माकम् अस्तु भवतु इष्टकामधुक् इष्टान् अभिप्रेतान् कामान् फलविशेषान् दोग्धीति इष्टकामधुक्। कथम्? 11. श्लोकः। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। अन्वयः। अनेन यूयं देवान् भावयत ते देवाः वः भावयन्तु एवं परस्परं भावयन्तः परं श्रेयः अवाप्स्यथ। भाष्यम्। देवान् इन्द्रादीन् भावयत वर्धयत अनेन यज्ञेन ते देवा भावयन्तु आप्याययन्तु वृष्ट्यादिना वः युष्मान् एवं परस्परम् अन्योन्यं भावयन्तः श्रेयः परं मोक्षलक्षणं ज्ञानप्राप्तिक्रमेण अवाप्स्यथ स्वर्गं वा परं श्रेयः अवाप्स्यथ। किञ्च 12. श्लोकः। इष्टान् भोगान् हि वो देवो दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते स्तेन एव सः। अन्वयः। यज्ञभाविताः देवाः वः इष्टान् भोगान् दास्यन्ते तैः दत्तान् एभ्यः अप्रदाय यः भुङ्क्ते सः हि स्तेनः एव। भाष्यम्। इष्टान् अभिप्रेतान् भोगान् हि वः युष्मभ्यं देवाः दास्यन्ते वितरिष्यन्ति। स्त्रीपशुपुत्रादीन् यज्ञभाविताः यज्ञैः वर्धिताः तोषिताः इत्यर्थः। तैः देवैः दत्तान् भोगान् अप्रदाय अदत्त्वा आनृण्यम् अकृत्वा इत्यर्थः। एभ्यः देवेभ्यः यः भुङ्क्ते स्वदेहेन्द्रियाण्येव तर्पयति स्तेन एव तस्कर एव सः देवादि स्वापहारी। ये पुनः 13. श्लोकः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्वयः। यज्ञशिष्ट आशिनः सन्तः सर्वकिल्बिषैः मुच्यन्ते ये तु आत्मकारणात् पचन्ति ते पापाः अघं भुञ्जते। भाष्यम्। देवयज्ञादीन् निर्वर्त्य तच्छिष्टम् अशनम् अमृताख्यम्
अशितुं शीलं येषां ते यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः सर्वपापैः चुल्यादिपञ्चसूनाकृतैः प्रमादकृतहिंसादिजनितैश्च अन्यैः। ये तु आत्मम्भरयः भुञ्जते ते तु अघं पापं स्वयम् अपि पापाः। ये पचन्ति पाकं निर्वर्तयन्ति आत्मकारणात् आत्महेतोः। इतश्च अधिकृतेन कर्म कर्तव्यं जगच्चक्रप्रवृत्तिहेतुर्हि कर्म कथमिति उच्यते। 14. श्लोकः। अन्नाद् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्मसमुद्भवः। अन्वयः। भूतानि अन्नात् भवन्ति पर्जन्यात् अन्नसम्भवः। पर्जन्यः यज्ञात् भवति यज्ञः कर्मसमुद्भवः। भाष्यम्। अन्नात् भुक्तात् लोहितरेतः परिणतात् प्रत्यक्षं भवन्ति जायन्ते भूतानि। पर्जन्यात् वृष्टेः अन्नस्य सम्भवः अन्नसम्भवः। यज्ञात् भवति पर्जन्यः अग्नौ प्रास्ताहुतिः सम्यग् आदित्यम् उपतिष्ठते। आदित्यात् जायते वृष्टिः वृष्टेः अन्नं ततः प्रजाः इति स्मृतेः। यज्ञः अपूर्वम् स च यज्ञः कर्मसमुद्भवः। ऋत्विग् यजमानयोश्च व्यापारः कर्म तत्समुद्भवः यस्य यज्ञस्य अपूर्वस्य स यज्ञः कर्मसमुद्भवः। तच्च एवंविधं कर्म कुतो जातम् इत्याह। 15. श्लोकः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। अन्वयः। कर्म ब्रह्म उद्भवं विद्धि ब्रह्म अक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म यज्ञे नित्यं प्रतिष्ठितम्। भाष्यम्। कर्म ब्रह्मोद्भवं ब्रह्म वेदः सः उद्भवः कारणं प्रकाशको यस्य तत्कर्म ब्रह्मोद्भवं विद्धि विजानीहि। ब्रह्म पुनः वेदाख्यम् अक्षरसमुद्भवम् अक्षरं ब्रह्म परमात्मा समुद्भवो यस्य तत् अक्षरसमुद्भवम् ब्रह्म वेद इति अर्थः। यस्मात् साक्षात् परमात्माख्यात् अक्षरात् पुरुषनिश्वासवत् समुद्भूतं ब्रह्म तस्मात् सर्वार्थप्रकाशकत्वात् सर्वगतम् सर्वगतम् अपि सत् नित्यं सदा यज्ञविधिप्रधानत्वात् यज्ञे प्रतिष्ठितम्। 16. श्लोकः। एवं प्रवर्तितं चक्रं नानुवर्तयति यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। अन्वयः। हे पार्थ एवं प्रवर्तितं चक्रं यः इह न अनुवर्तयति सः इन्द्रिय आरामः अघायुः मोघं जीवति। भाष्यम्। एवं इत्थम् ईश्वरेण वेदयज्ञपूर्वक जगच्चक्रं प्रवर्तितं न अनुवर्तयति। इह लोके यः कर्मणि अधिकृतः सन् अघायुः अघं पापम् आयुः जीवनं यस्य सः अघायुः पापजीवनः इति यावत्। इन्द्रियारामः इन्द्रियैः आरामः आरमणम् आक्रीडा विषयेषु यस्य सः इन्द्रियारामः मोघं वृथा हे पार्थ स जीवति। तस्मात् अज्ञेन अधिकृतेन कर्तव्यम् एव कर्मेति प्रकरणार्थः। प्राक् आत्मज्ञाननिष्ठा योग्यता प्राप्तेः तादर्थ्येन कर्मयोगानुष्ठानम् अधिकृतेन अनात्मज्ञेन कर्तव्यम् एव इत्येतत् न कर्मणाम् अनारम्भात् इत्यत आरभ्य
शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः इति एवम् अन्तेन प्रतिपाद्य यज्ञार्थात् कर्मणोऽन्यत्र इत्यादिना मोघं स्पार्थ स जीवति इति एवम् अन्तेनापि ग्रन्थेन प्रासंगिकम् अधिकृतस्य अनात्मविदः कर्म अनुष्ठाने बहुकारणम् उक्तम् तत् अकरणे च दोषसंकीर्तनं कृतम्। एवं स्थिते किम् एवं प्रवर्तितं चक्रं सर्वेण अनुवर्तनीयम् आहोस्वित् पूर्वोक्त कर्मयोग अनुष्ठान उपायप्राप्याम् अनात्मविदः ज्ञानयोगेनैव निष्ठाम् आत्मविद्भिः सांख्यैः अनुष्ठेयाम् अप्राप्तेनैव इत्येवम् अर्थम् अर्जुनस्य प्रश्नम् आशङ्क्य स्वयम् एव वा शास्त्रार्थस्य विवेकप्रतिपत्त्यर्थम् एतं वै तम् आत्मानं विदित्वा निवृत्तम् मिथ्याज्ञानाः सन्तः ब्राह्मणाः मिथ्याज्ञानवद्भिः अवश्यं कर्तव्येभ्यः पुत्रैषणादिभ्यो व्युत्थायाथ भिक्षाचर्यं शरीरस्थितिमात्रप्रयुक्तं चरन्ति न तेषाम् आत्मज्ञाननिष्ठा व्यतिरेकेन अन्यत् कार्यम् अस्ति इत्येवं श्रुत्यर्थम् इह गीताशास्त्रे प्रतिपिपादयिषितम् आविष्कुर्वन् आह भगवान्। 17 श्लोकः। यस्त्वात्मरतिरेव स्याद् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। अन्वयः यः तु मानवः आत्मरतिः एव आत्मतृप्तः च आत्मनि एव च सन्तुष्टः स्यात् तस्य कार्यं न विद्यते। भाष्यम् यस्तु सांख्यः आत्मज्ञाननिष्ठः आत्मरतिः आत्मनि एव रतिः न विषयेषु यस्य सः आत्मरतिरेव स्यात् भवेत् आत्मतृप्तश्च आत्मनैव तृप्तः न अन्नरसादिना सह मानवः मनुष्यः सन्न्यासी आत्मन्येव च सन्तुष्टः। सन्तोषो हि बाह्यार्थलाभे सर्वस्य भवति तम् अनपेक्ष्य आत्मनि एव च सन्तुष्टः सर्वतः वीततृष्ण इति एतत्। यः ईदृशः आत्मवित् तस्य कार्यं करणीयं न विद्यते न अस्ति इति अर्थः। किञ्च 18 श्लोकः। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। 18 श्लोकः। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। अन्वयः इह कृतेन तस्य अर्थः न एव अकृतेन अपि कश्चन अस्य अर्थः न तथा सर्वभूतेषु च अस्य कश्चित् अर्थव्यपाश्रयः न। भाष्यम् नैव तस्य परमात्मरतेः कृतेन कर्मणा अर्थः प्रयोजनम् अस्ति। अस्तु तर्हि अकृतेन अकरणेन प्रत्यवायाख्यः अनर्थः न अकृतेन इह लोके कश्चन कश्चित् अपि प्रत्यवायप्राप्तिरूपः आत्महानिलक्षणो वा नैव अस्ति। न च अस्य सर्वभूतेषु ब्रह्मादि स्थावरान्तेषु भूतेषु कश्चित् अर्थव्यपाश्रयः प्रयोजननिमित्तक्रियासाध्यः व्यपाश्रयः व्यपाश्रयणम् आलम्बनं कञ्चित् भूतविशेषम् आश्रित्य न साध्यः कश्चिदर्थः अस्ति।
येन तदर्था क्रिया अनुष्ठेया स्यात्। न त्वम् एतस्मिन् सर्वतः सम्प्लुतोदकस्थानीये सम्यक् दर्शने वर्तसे। यतः एवम्। 19 श्लोकः। तस्मादसक्तः सततम् कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म परम् आप्नोति पुरुषः। सुप्रीम्। भाष्यम्। तस्माद् असक्तः संगवर्जितः सततं सर्वदा कार्यं कर्तव्यं नित्यं कर्म समाचर निर्वर्तय। असक्तो हि यस्मात् समाचरन् ईश्वरार्थं कर्म कुर्वन् परं मोक्षम् आप्नोति पुरुषः सत्त्वशुद्धिद्वारेण इति अर्थः। यस्माच्च 20तमः श्लोकः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुम् अर्हसि। अन्वयः। हि जनक आदयः कर्मणा एव संसिद्धिम् आस्थिताः। त्वम् अपि लोकसङ्ग्रहम् एव सम्पश्यन् कर्तुम् अर्हसि। भाष्यम्। कर्मणैव हि यस्मात् पूर्वे क्षत्रियाः विद्वांसः संसिद्धिम् मोक्षम् गन्तुम् आस्थिताः प्रवृत्ताः। के जनकादयः जनका अश्वपति प्रभृतयः। यदि ते प्राप्त सम्यक् दर्शनाः ततः लोकसंग्रहार्थं प्रारब्धकर्मत्वात् कर्मणा सहैव असन्न्यस्यैव कर्म संसिद्धिम् आस्थिता इति अर्थः। अथ अप्राप्त सम्यक् दर्शनाः जनकादयः तदा कर्मणा सत्त्वशुद्धिसाधनभूतेन क्रमेण संसिद्धिम् आस्थिता इति व्याख्येयः श्लोकः। अथ मन्यसे पूर्वैरपि जनकादिभिः अजानद्भिः एव कर्तव्यं कर्म कृतम् तावता न अवश्यम् अन्येन कर्तव्यं सम्यक् दर्शनवता कृतार्थेन इति। तथापि प्रारब्धकर्मायत्तः त्वं लोकसङ्ग्रहम् एव अपि लोकस्य उन्मार्गप्रवृत्तिनिवारणं लोकसङ्ग्रहः तम् एव अपि प्रयोजनं सम्पश्यन् कर्तुम् अर्हसि। लोकसङ्ग्रहः किमर्थं कर्तव्य इति उच्यते। 21 श्लोकः। यद्यद् आचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। भाष्यम्। यद्यत् कर्म आचरति करोति श्रेष्ठः प्रधानः तत्तद् एव कर्म आचरति इतरः अन्यः जनः तद् अनुगतः। किञ्च सः श्रेष्ठः यत् प्रमाणं कुरुते लौकिकं वैदिकं वा लोकः तत् अनुवर्तते तदेव प्रमाणीकरोति इत्यर्थः। यदि अत्र ते लोकसङ्ग्रहकर्तव्यतायां विप्रतिपत्तिः तर्हि मां किं न पश्यसि। 22 श्लोकः। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तं व्यवर्त एव च कर्मणि। अन्वयः। हे पार्थ, यद्यपि मे त्रिषु लोकेषु किञ्चन कर्तव्यं न अस्ति, अनवाप्तम् अवाप्तव्यं च न अस्ति, तथा अपि अहं कर्मणि वर्ते एव। भाष्यम्। न मे मम पार्थ न अस्ति न विद्यते कर्तव्यं त्रिषु अपि लोकेषु किञ्चन किञ्चिद् अपि। कस्मात् न अनवाप्तम् अप्राप्तम् अवाप्तव्यम् अप्रापणीयम्
तथापि वर्ते एव च कर्मणि अहम्। त्रयोविंशः श्लोकः। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। अन्वयः। यदि हि अहम् अतन्द्रितः सन् कर्मणि जातु न वर्तेयं तर्हि हे पार्थ मनुष्याः सर्वशः मम वर्त्म अनुवर्तन्ते। भाष्यम्। यदि हि पुनः अहं न वर्तेय जातु कदाचित् कर्मणि अतन्द्रितः अनलसः सन् मम श्रेष्ठस्य सतः वर्त्म मार्गम् अनुवर्तन्ते मनुष्याः हे पार्थ सर्वशः सर्वप्रकारैः। चतुर्विंशः श्लोकः। उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् संकरस्य च कर्ता स्याम् उपहन्याम् इमाः प्रजाः। अन्वयः। अहम् कर्म न कुर्याम् चेत् इमे लोकाः उत्सीदेयुः संकरस्य कर्ता स्याम् इमाः प्रजाः च उपहन्याम्। भाष्यम्। उत्सीदेयुः विनश्येयुः इमे सर्वे लोकाः लोकस्थितिनिमित्तस्य कर्मणः अभावात् न कुर्याम् कर्म चेत् अहम् किञ्च संकरस्य च कर्ता स्याम् तेन कारणेन उपहन्याम् इमाः प्रजाः। प्रजानाम् अनुग्रहाय प्रवृत्तः उपहतिम् उपहननम् कुर्याम् इति अर्थः। मम ईश्वरस्य अननुरूपम् आपद्येत। यदि पुनः अहम् इव त्वम् कृतार्थबुद्धिः आत्मवित् अन्यो वा तस्यापि आत्मनः कर्तव्य अभावे अपि परानुग्रह एव कर्तव्य इत्याह। पंचविंशः श्लोकः। सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसंग्रहम्। अन्वयः। हे भारत अविद्वांसः यथा कर्मणि सक्ताः कर्म कुर्वन्ति तथा लोकसंग्रहं चिकीर्षुः विद्वान् असक्तः सन् कर्म कुर्यात्। भाष्यम्। सक्ताः कर्मणि अस्य कर्मणः फलम् मम भविष्यति इति केचित् अविद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वान् आत्मवित् तथा असक्तः सन्। तद्वत् किमर्थं करोति तत् शृणु। चिकीर्षुः कर्तुमिच्छुः लोकसंग्रहम्। एवं लोकसंग्रहं चिकीर्षोः न मम आत्मविदः कर्तव्यम् अस्ति अन्यस्य वा लोकसंग्रहं मुक्त्वा ततः तस्य आत्मविदः इदम् उपदिश्यते। षड्विंशः श्लोकः। न बुद्धिभेदं जनयेद् अज्ञानां कर्मसंज्ञिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। अन्वयः। विद्वान् कर्मसंज्ञिनाम् अज्ञानां बुद्धिभेदं न जनयेत् किन्तु युक्तः समाचरन् सर्वकर्माणि जोषयेत्। भाष्यम्। बुद्धेर्भेदः बुद्धिभेदः। मया इदं कर्तव्यं भोक्तव्यं च अस्य कर्मणः फलम् इति निश्चयरूपाया बुद्धेः भेदनं चालनं बुद्धिभेदः तं न जनयेत् न उत्पादयेत् अज्ञानाम् अविवेकिनाम् कर्मसंज्ञिनाम् कर्मणि आसक्तानाम् आसंगवताम्। किं नु कुर्यात् जोषयेत् कारयेत् सर्वकर्माणि विद्वान् स्वयं तदेव अविदुषां कर्म युक्तः अभियुक्तः समाचरन्। अविद्वानज्ञः कथं कर्मसु सज्जते इत्याह। सप्तविंशः श्लोकः।
प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते। अन्वयः प्रकृतेः गुणैः कर्माणि सर्वशः क्रियमाणानि सन्ति, परन्तु अहङ्कारविमूढ आत्मा अहं कर्ता इति मन्यते। प्रकृतिः प्रधानं सत्त्वरजस्तमसां गुणानां साम्यावस्था। तस्याः प्रकृतेः गुणैः विकारैः कार्यकरणरूपैः क्रियमाणानि कर्माणि लौकिकानि शास्त्रीयाणि च सर्वशः सर्वप्रकारैः अहङ्कारविमूढात्मा कार्यकरणसङ्घातात्मप्रत्ययः अहङ्कारः तेन विविधं नानाविधं मूढः आत्मा अन्तःकरणं यस्य सः अयं कार्यकरणधर्मा कार्यकरणाभिमानी अविद्यया कर्माणि आत्मने मन्यमानः तत्तत्कर्मणाम् अहं कर्ता इति मन्यते। यः पुनर्विद्वान्। 28 श्लोकः। तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। अन्वयः हे महाबाहो, गुणकर्मविभागयोः तत्त्ववित्तु गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित् तु महाबाहो, कस्य तत्त्ववित्? गुणकर्मविभागयोः गुणविभागस्य कर्मविभागस्य च तत्त्ववित् इत्यर्थः। गुणाः करणात्मकाः गुणेषु विषयात्मकेषु वर्तन्ते, न आत्मा इति मत्वा न सज्जते, सक्तिं न करोति। ये पुनः। 29 श्लोकः। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। अन्वयः प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते तान् अकृत्स्नविदः मन्दान् कृत्स्नवित् न विचालयेत्। भाष्यम्। प्रकृतेः गुणैः सम्यक् मूढाः सम्मोहिताः सन्तः सज्जन्ते गुणानां कर्मसु गुणकर्मसु वयं कर्म कुर्मः फलाय इति। तान् कर्मसंज्ञिनः अकृत्स्नविदः कर्मफलमात्रदर्शिनः मन्दान् मन्दप्रज्ञान् कृत्स्नवित् आत्मवित् स्वयं न विचालयेत्, बुद्धिभेदकरणम् एव चालनं तत् न कुर्यात् इत्यर्थः। कथं पुनः कर्मणि अधिकृतेन अज्ञेन मुमुक्षुणा कर्म कर्तव्यम् इति उच्यते। 30 श्लोकः। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। अन्वयः मयि अध्यात्मचेतसा सर्वाणि कर्माणि सन्न्यस्य निराशीः निर्ममः विगतज्वरः भूत्वा युध्यस्व। भाष्यम्। मयि वासुदेवे परमेश्वरे सर्वज्ञे सर्वात्मनि सर्वाणि कर्माणि सन्न्यस्य निक्षिप्य अध्यात्मचेतसा विवेकबुद्ध्या अहं कर्ता ईश्वराय भृत्यवत् करोमि इति अनया बुद्ध्या किंच निराशीः त्यक्त आशीः निर्ममः मम भावश्च निर्गतः यस्य तव स त्वं निर्ममो भूत्वा युध्यस्व विगतज्वरः विगतसन्तापः विगतशोकः सन् इति अर्थः। यद् एतत् मम मतं कर्म कर्तव्यम् इति सप्रमाणमुक्तं तत् तथा। 31 श्लोकः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। अन्वयः
ये मानवाः श्रद्धावन्तः अनसूयन्तः इदं मे मतं नित्यम् अनुतिष्ठन्ति ते अपि कर्मभिः मुच्यन्ते। भाष्यम् ये मे मदीयम् इदं मतं नित्यम् अनुतिष्ठन्ति अनुवर्तन्ते मानवाः मनुष्याः श्रद्धावन्तः श्रद्दधानाः अनसूयन्तः असूयां च मयि परमगुरौ वासुदेवे अकुर्वन्तः मुच्यन्ते ते अपि एवं भूताः कर्मभिः धर्म अधर्माख्यैः। 32 श्लोकः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। अन्वयः ये तु एतत् अभ्यसूयन्तः मे मतं न अनुतिष्ठन्ति तान् सर्वज्ञानविमूढान् अचेतसः नष्टान् विद्धि। ये तु तद्विपरीताः एतत् मम मतम् अभ्यसूयन्तः निन्दन्तः न अनुतिष्ठन्ति न अनुवर्तन्ते मे मतम् सर्वेषु ज्ञानेषु विविधं मूढाः ते सर्वज्ञानविमूढान् तान् विद्धि जानीहि नष्टान् नाशं गतान् अचेतसः अविवेकिनः। कस्मात् पुनः कारणात् त्वदीयं मतं न अनुतिष्ठन्ति परधर्मान् अनुतिष्ठन्ति स्वधर्मं च न अनुवर्तन्ते त्वत्प्रतिकूलाः कथं न बिभ्यति त्वच्छासनात् अतिक्रमदोषात् तत्र आह। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। अन्वयः ज्ञानवान् अपि स्वस्याः प्रकृतेः सदृशं चेष्टते भूतानि प्रकृतिं यान्ति निग्रहः किं करिष्यति। वेल। भाष्यम् सदृशम् अनुरूपं चेष्टते चेष्टां करोति कस्य स्वस्याः स्वकीयायाः प्रकृतेः। प्रकृतिर्नाम पूर्वकृत धर्म अधर्मादि संस्कारः वर्तमानजन्मादौ अभिव्यक्तः सा प्रकृतिः। तस्याः सदृशम् एव सर्वो जन्तुः ज्ञानवानपि चेष्टते। किं पुनर्मूर्खः। तस्मात् प्रकृतिं यान्ति अनुगच्छन्ति भूतानि प्राणिनः। निग्रहः निषेधरूपः किं करिष्यति मम वा अन्यस्य वा। यदि सर्वो जन्तुः आत्मनः प्रकृतिसदृशम् एव चेष्टते न च प्रकृतिशून्यः कश्चित् अस्ति ततः पुरुषकारस्य विषयान् उपपत्तेः शास्त्रानर्थक्यप्राप्तौ इदम् उच्यते। 34 श्लोकः। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशम् आगच्छेत् तौ ह्यस्य परिपन्थिनौ। अन्वयः इन्द्रियस्य अर्थे इन्द्रियस्य रागद्वेषौ व्यवस्थितौ तयोः वशम् न आगच्छेत् तौ हि अस्य परिपन्थिनौ। भाष्यम् इन्द्रियस्येन्द्रियस्य अर्थे सर्वेन्द्रियाणाम् अर्थे शब्दादिविषये इष्टे रागः अनिष्टे द्वेषः इति एवं प्रतीन्द्रियार्थं रागद्वेषौ अवश्यं भाविनौ तत्र अयं पुरुषकारस्य शास्त्रार्थस्य च विषय उच्यते। शास्त्रार्थे प्रवृत्तः पूर्वमेव रागद्वेषयोः वशं न आगच्छेत्। या हि पुरुषस्य प्रकृतिः सा रागद्वेषपुरस्सरैव स्वकार्ये पुरुषं प्रवर्तयति। तदा स्वधर्मपरित्यागः परधर्मानुष्ठानं च भवति। यदा पुनः रागद्वेषौ तत्प्रतिपक्षेण नियमयति तदा शास्त्रदृष्टिरेव पुरुषः भवति न प्रकृतिवशः।
तस्मात् तयोः रागद्वेषयोः वशं न आगच्छेत्, यतः तौ हि अस्य पुरुषस्य परिपन्थिनौ श्रेयो मार्गस्य विघ्नकर्तारौ तस्करौ इव पथि इत्यर्थः। तत्र रागद्वेषप्रयुक्तो मन्यते शास्त्रार्थम् अपि अन्यथा परधर्मोऽपि धर्मत्वात् अनुष्ठेय इव एव इति तद् असत्। 35 श्लोकः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्, स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अन्वयः। स्वनुष्ठितात् परधर्मात् विगुणः स्वधर्मः अपि श्रेयान्, स्वधर्मे निधनं श्रेयः परधर्मः भय आवहः of danger। भाष्यम्। श्रेयान् प्रशस्यतरः स्वधर्मः स्वधर्मः विगुणः अपि विगतगुणोऽपि अनुष्ठीयमानः परधर्मात् स्वनुष्ठितात् साद्गुण्येन सम्पादिताद् अपि, स्वधर्मे स्थितस्य निधनं मरणम् अपि श्रेयः परधर्मे स्थितस्य जीवितात्। कस्मात्? परधर्मः भयावहः नरकादिलक्षणं भयम् आवहति यतः। यद्यपि अनर्थमूलं ध्यायतो विषयान् पुंसः इति रागद्वेषौ ह्यस्य परिपन्थिनौ इति च उक्तं, विक्षिप्तम् अनवधारितं च तदुक्तम्। तत् संक्षिप्तं निश्चितं च इदम् एव इति ज्ञातुम् इच्छन् अर्जुनः उवाच, ज्ञाते हि तस्मिन् तदुच्छेदाय यत्नं कुर्याम् इति। 36 श्लोकः। अर्जुन उवाच, अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः, अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। अन्वयः। हे वार्ष्णेय, अथ केन प्रयुक्तः अयं पुरुषः अनिच्छन् अपि बलात् नियोजितः इव पापं चरति। भाष्यम्। अथ केन हेतुभूतेन प्रयुक्तः सन् राज्ञेव भृत्यः अयं पापं कर्म चरति आचरति पुरुषः स्वयं अनिच्छन् अपि। हे वार्ष्णेय, वृष्णिकुलप्रसूत, बलात् इव नियोजितः राज्ञेव इत्युक्तो दृष्टान्तः। शृणुत्वं तं वैरिणं सर्व अनर्थकरं यं त्वं पृच्छसि इति भगवान् उवाच। 37 श्लोकः। श्रीभगवानुवाच, काम एष क्रोध एष रजोगुणसमुद्भवः, महाशनो महापाप्मा विध्येनम् इह वैरिणम्। अन्वयः। रजः गुणसमुद्भवः महापाप्मा महाअशनः एषः कामः एषः क्रोधः अस्ति, त्वम् एनम् इह वैरिणम् विद्धि। भाष्यम्। ऐश्वरस्य समग्रस्य धर्मस्य यशसः श्रियः, वैराग्यस्य अथ मोक्षस्य षण्णां भग इतिङ्गना। ऐश्वर्यादिषट्कं यस्मिन् वासुदेवे नित्यम् अप्रतिबद्धत्वेन सामस्त्येन च वर्तते, उत्पत्तिं प्रलयं चैव भूतानामागतिं गतिम् वेत्ति विद्याम् अविद्यां च स वाच्यो भगवान् इति। उत्पत्त्यादिविषयं च विज्ञानं यस्य स वासुदेवः वाच्यः भगवान् इति। काम एषः सर्वलोकशत्रुः यन्निमित्ता सर्वान् अर्थप्राप्तिः प्राणिनाम्। स एष कामः प्रतिहतः केनचित् क्रोधत्वेन परिणमते, अतः क्रोधः अपि एष एव रजोगुणसमुद्भवः, रजश्च तद्गुणश्च रजोगुणः स समुद्भवः यस्य सः कामः रजोगुणसमुद्भवः।
रजोगुणस्य वा समुद्भवः। कामो हि उद्भूतः रजः प्रवर्तयन् पुरुषं प्रवर्तयति। तृष्णया हि अहङ्कारितः इति दुःखिनां रजः कार्ये सेवादौ प्रवृत्तानां प्रलापः श्रूयते। महाशनः महत् अशनम् अस्य इति महाशनः, अत एव महापाप्मा। कामेन हि प्रेरितः जन्तुः पापं करोति। अतः विद्धि एनं कामम् इह संसारे वैरिणम्। कथं वैरी इति दृष्टान्तैः प्रत्याययति। 38 श्लोकः। धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च, यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम्। अन्वयः। यथा धूमेन वह्निः यथा च मलेन आदर्शः आव्रियते, यथा उल्बेन गर्भः आवृतः, तथा तेन इदम् आवृतम्। भाष्यम्। धूमेन सहजेन आव्रियते वह्निः प्रकाशात्मकः अप्रकाशात्मकेन, यथा वा आदर्शो मलेन च, यथा उल्बेन च जरायुना गर्भवेष्टनेन आवृतः आच्छादितः गर्भः, तथा तेन इदम् आवृतम्। किं पुनस्तत् इदं शब्दवाच्यं यत् कामेन आवृतम् इति उच्यते। 39 श्लोकः। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा, कामरूपेण कौन्तेय दुष्पूरेणानलेन च। अन्वयः। हे कौन्तेय, नित्यवैरिणा एतेन दुष्पूरेण कामरूपेण च अनलेन ज्ञानिनः ज्ञानम् आवृतम्। भाष्यम्। आवृतम् एतेन ज्ञानम् ज्ञानिनः नित्यवैरिणा। ज्ञानी हि जानाति अनेन अहम् अनर्थे प्रयुक्तः इति पूर्वमेव। दुःखी च भवति नित्यमेव। अतः असौ ज्ञानिनो नित्यवैरी न तु मूर्खस्य। स हि कामं तृष्णाकाले मित्रम् इव पश्यन् तत्कार्ये दुःखे प्राप्ते जानाति तृष्णया अहम् दुःखित्वम् आपादितः इति न पूर्वमेव। अतः ज्ञानिन एव नित्यवैरी। किं रूपेण? कामरूपेण। कामः इच्छैव रूपम् अस्य इति कामरूपः, तेन दुष्पूरेण दुःखेन पूरणम् अस्य इति दुष्पूरः, तेन अनलेन न अस्य अलम् पर्याप्तिः विद्यते इति अनलः, तेन च। किम् अधिष्ठानः पुनः कामः ज्ञानस्य आवरणत्वेन वैरी सर्वस्य लोकस्य इति अपेक्षायाम् आह। ज्ञाते हि शत्रोः अधिष्ठाने सुखेन निबर्हणं कर्तुं शक्यत इति। 40 श्लोकः। इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते, एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। अन्वयः। इन्द्रियाणि मनः बुद्धिः अस्य अधिष्ठानम् उच्यते, एषः एतैः ज्ञानम् आवृत्य देहिनम् विमोहयति। भाष्यम्। इन्द्रियाणि मनः बुद्धिश्च अस्य कामस्य अधिष्ठानम् आश्रयः उच्यते। एतैः इन्द्रियादिभिः आश्रयैः विमोहयति विविधम् मोहयति एष कामः ज्ञानम् आवृत्य आच्छाद्य देहिनम् शरीरिणम्। यतः एवम्। 41 श्लोकः। तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ, पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम्। अन्वयः। हे भरतर्षभ, तस्मात् त्वम् आदौ इन्द्रियाणि नियम्य ज्ञानविज्ञाननाशनम् एनं पाप्मानं प्रजहि हि। भाष्यम्।
तस्मात् त्वम् इन्द्रियाणि आदौ पूर्वमेव नियम्य वशीकृत्य भरतर्षभ पाप्मानं पापाचारं कर्म प्रजहिः परित्यज्य एनं प्रकृतं वैरिणं ज्ञानविज्ञाननाशनं ज्ञानं शास्त्रतः आचार्यतः च आत्मादीनाम् अवबोधः विज्ञानं विशेषतः तत् अनुभवः तयोः ज्ञानविज्ञानयोः श्रेयः प्राप्तिहेत्वोः नाशनं नाशकरं प्रजहिः आत्मनः परित्यजेत्यर्थः। इन्द्रियाण्यादौ नियम्य कामं शत्रुं जहिः इति उक्तम्। तत्र किम् आश्रयः कामं जह्यात् इति उच्यते। 24 श्लोकः। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः। अन्वयः इन्द्रियाणि पराणि आहुः इन्द्रियेभ्यः पुनः परं मनसः तु बुद्धिः परा यः तु बुद्धेः परतः सः आत्मा अस्ति। भाष्यम् इन्द्रियाणि श्रोत्रादीनि पंच देहं स्थूलं बाह्यं परिच्छिन्नं च अपेक्ष्य सौक्ष्म्यान्तरत्वव्यापित्वाद्यपेक्षया पराणि प्रकृष्टानि आहुः पंडिताः। तथा इन्द्रियेभ्यः परं मनः संकल्प विकल्पात्मकम् तथा मनसः तु परा बुद्धिः निश्चयात्मिका। तथा यः सर्वदृश्येभ्यः बुध्यन्तेभ्यः आभ्यन्तरः यं देहिनम् इन्द्रियादिभिः आश्रयैः युक्तः कामः ज्ञानावरणद्वारेण मोहयति इति उक्तम्। बुद्धेः परतः तु सः बुद्धेः द्रष्टा पर आत्मा। ततः किम् 43 श्लोकः। एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। अन्वयः हे महाबाहो एवं आत्मानं बुद्धेः परं बुद्ध्वा आत्मना आत्मानं संस्तभ्य कामरूपं दुरासदं शत्रुं जहि। भाष्यम् एवं बुद्धेः परम् आत्मानं बुद्ध्वा ज्ञात्वा संस्तभ्य सम्यक् स्तम्भनं कृत्वा आत्मानं स्वेनैव आत्मना संस्कृतेन मनसा सम्यक् समाधाय इति अर्थः। जहि एनं शत्रुं हे महाबाहो कामरूपं दुरासदं दुःखेन आसदः आसादनं प्राप्तिः यस्य तं दुरासदं दुर्विज्ञेय अनेकविशेषम् इति। इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये तृतीयोऽध्यायः।